Chalo, chalo. No, let me sit and drive. Let me at least sit in that place. Would you like to drive it as well? Oh, no, I don't have license. So this is the gear, right? This is the gear. Yeah. As per neutral, reverse, and drive. What you can drive. No, I don't have license. I'm not rated to drive. That's what we thought. So What is the range of the vehicle? this will run between 150 and 200 kilometers. It has 230 kilowatt hour battery. It has aluminum composite structure. It has electronic stability program so that double decker height is No flipping over. no flipping over. It has an electronic stability program. So we are the only one manufacturing, and we are running it. Almost 90 buses are running across India. 90 are running on it. 50 in Mumbai. Double decker. Double decker in Kolaba area. And 10 about in Gujarat, Orissa, 10 Kerala, Hyderabad. Back door. Good question. I don't know how to open. He will open. So we'll all sit in the back. Let us take you upstairs. Come upstairs. What, you want me to take a picture? Come. Okay, chalo. Sir, once that's your place, sir. Chalo. Now we'll go up. ಓಂ ಗಣಾನಾಂ ತ್ವಾ ಗಣಪತಿಂ ಹವಾಮಹೇ ಕವಿಂ ಕವೀನಾಮುಪಮಶ್ರವಸ್ತಮಂ ಜ್ಯೇಷ್ಠರಾಜಂ ಬ್ರಹ್ಮಣಾಂ ಬ್ರಹ್ಮಣಸ್ಪತ ಆನಃ ಶೃಣ್ವನ್ನೋತಿಭಿಃ ಸೇದಸಾದನಂ घृतेन त्वं त्वं घृतेन घृतेन त्वं तनुवस्तनुवस्त्वं घृतेन घृतेन त्वं तनुवः त्वं तनुवस्तनुवस्त्वं त्वं तनुवो वर्धयस्व वर्धयस्व तनुवस्त्वं त्वं तनुवो वर्धयस्व तनुवो वर्धयस्व वर्धयस्व तनुवस्तनुवो वर्धयस्व सत्या सत्या वर्धयस्व तनुवस्तनुवो वर्धयस्व सत्याः वर्धयस्व सत्या सत्या वर्धयस्व वर्धयस्व सत्या सन्त सन्त सत्या वर्धयस्व वर्धयस्व सत्या सन्तु
सत्याः सन्तु सन्तु सत्याः सत्याः सन्तु यजमानस्य यजमानस्य सन्तु सत्याः सत्याः सन्तु यजमानस्य सन्तु यजमानस्य यजमानस्य सन्तु सन्तु यजमानस्य कामाः कामा यजमानस्य सन्तु सन्तु यजमानस्य कामाः यजमानस्य कामाः कामा यजमानस्य यजमानस्य कामाः कामा इति कामाः वक्त्राब्जे भाग्यलक्ष्मीः करतलकमले सर्वदा दानलक्ष्मीः दोर्दण्डे वीरलक्ष्मीः हृदयसरसिजे भूतकारुण्यलक्ष्मीः खड्गाग्रे शौर्यलक्ष्मीः निखिलगुणगणाडम्बरे कीर्तिलक्ष्मीः सर्वाङ्गे सौम्यलक्ष्मीः त्वयि तु विजयतां सर्वसाम्राज्यलक्ष्मीः श्रीर्वर्चस्वमायुष्यमारोग्यमाविधात् शोभामानं महीयते धान्यं धनं वशं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः शतमानं भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति। महाकाली आय वसेदो भव विष्णुरेव श्रीमान् भव ब्रह्मायुराजुर्भव आयुराजुर्भव धान्यं धनं वशं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः। महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी कनकदुर्गाम्बा परदेवता अनुग्रह प्रसाद फल सिद्धिरस्तु अखंड व्यापाराभिवृद्धिरस्तु।